मृत्युंजयाय सर्वेश्वराय सदाशिवाय शंकराय श्रीमन्महादेवाय नमः। पशूनां पदये नमो नमः। नमो नमो भक्ताय विद्यादिनेन्द्राणां पदये नमो नमो पदये नमो नमो भवत्सेत्रां पदये नमो नमो रुद्रायात्राणां पदये नमो नमः। उदाय हन्त्याय वनानां पदये नमो नमो रोगिराय सवये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय दक्षाणां पदये नमो नमो भुवन्तये वारिवत्सराय औषधीनां पदये नमो नमः। उच्चये घोषाय क्रन्तय देवतीनां पदये नमो नमः। कृष्णमीताय दावदे तत्तरां पदये नमः। व्याधिनीनां पदये नमो नमः। पदये नमो नमो तत्तराणां पदये नमो नमो वन्दे परिवन्दे सायूनां पदये नमो नमो निकेतये पदये नमो नमः। पदये नमो नमो दिमत्यो नक्षत्रव्यक्तानां पदये नमो नमः। कुटीरेतराय कुलिञ्जानां पदये नमो नमः। विद्गच्छ वो नमो नमः। आतङ्कानेभ्यः सजदानेभ्यश्च वो नमो नमः। आयच्छो विदग्गच्छ वो नमो नमः। सत्यो विद्गच्छ वो नमो नमः। आदीनेभ्यश्च वो नमो नमः। स्वभ्यो जाग्रच्छ वो नमो नमः। चित्तभ्यो दावच्छ वो नमो नमः। सवाद्यस्तवावजित्तश्च वो नमो नमः। अस्तेभ्यो स्ववजित्तश्च वो नमः। महाव्याधिनेभ्यो विरुध्यन्येभ्यश्च वो नमो नमः। उगणाभ्यश्च वो नमो नमः। गुप्तेभ्यो दुष्टवदिभ्यश्च वो नमो नमो। राधेभ्यो राघवदिभ्यश्च वो नमो नमो। गणेभ्यो गणपतिभ्यश्च वो नमो नमो। विरोधेभ्यो विश्वरोधेभ्यश्च वो नमो नमो। अनन्तरातुल्यगणेभ्यश्च वो नमो नमो। रविद्वारदेभ्यश्च वो नमो नमो। रलेभ्यो रघवदिभ्यश्च वो नमो नमः। सेनाभ्यश्च वो नमो नमः। चतुर्भ्यश्च वो नमो नमः। कक्षभ्योदधारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः। उद्यतेभ्यो निधातेभ्यश्च वो नमो नमः। ऋषिभ्यो जन्मभ्यश्च वो नमो नमः। ऋषयश्च नित्यश्च वो नमो नमः। चक्रवदिभ्यश्च वो नमः। नमो भवाय च रुद्राय च सर्वाय च पशुपतये च नमो। नीलग्रीवाय च जगन्धाय च नमस्तभद्रिणे च गुप्तकेशाय नमस्ताय नमो विशाय च विविधाय च नमो। वेदुष्टमाय च शुभदे च नमो। नमो बृहदे च वर्षीयते च नमो। वृद्धाय च संवृद्धये च नमो। अग्र्याय च प्रथमाय च नमः। आकरेयाजुलाय च नमः। शीघ्राय च शैत्याय च नमः। भूम्याय च वसन्ताय च नमः। श्रोतस्याय च द्वीप्याय च नमो। ज्येष्ठाय च नित्याय च नमः। पूर्वजाय च वरदाय च नमो। मध्यमाय च अपकल्पाय च नमो। जगन्याय च बुद्धियाय च नमः। सोऽब्जाय च प्रतिहर्याय च नमो। याम्याय च जयम्याय च नमो। उर्वर्याय च कल्याय च नमः। श्लोक्याय च वसान्त्याय च नमो। वन्याय च कक्षाय च नमः। श्रवाय च प्रतिश्रवाय च नमः। शाश्वताय च नमः। शूराय च विन्दते च नमो। वर्मिणे च वरूधिने च नमो। बिल्मिने च कवचिते च नमः। सुधाय च सुरेणाय च नमो। दुन्दभ्याय च अनन्याय च नमो। कृष्णवे च प्रभुजाय च नमो। सुराय च प्रियाय च नमो। श्रीमते च नमः। श्रेष्ठे च वेदायिने च नमः। स्वायुधाय च सुधन्मने च नमः। शुद्ध्याय च भक्त्याय च नमः। काट्याय च नीत्याय च नमः। सूर्याय च सरस्याय च नमो। नाद्याय च वैसन्धाय च नमः। गोप्याय च वट्याय च नमो। वर्ष्याय च वर्ष्याय च नमो। वेद्याय च विद्युत्याय च नमः। इंद्रियाय च रस्याय च नमो। वाद्याय च रेक्याय च नमो। वास्तव्याय च वास्तवाय च नमः। सोमाय च विष्णाय च नमः। अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुणाचल अरुणाचल